प्रदोषै स्तोत्रं श्रीगणेशाय नमः जय देव जगन्नाथ जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वभरप्रदा जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते जयचन्द्रार्धशेखर जय कोट्यर्कसङ्कास जयानन्दगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जय नाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् एवमाराधयेद्देवम् पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी शर्वरोगनिवारणी शिवपूजा मया ख्याता शर्वाभीष्टफलप्रदा श्रीगणेशाय नमः जय जगन्नाथ जय शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वर जय निराधार जय विस्वंभराव्यय जय विस्वैकबंदेश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्रार्धशेखर जयकोट्यर्कसङ्कास जयानन्दगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जय नाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा आरोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यंतु दस्यवो राष्ट्रे जनाह संतु निरापद दुर्भिक्ष मरिसंतापा शमं यांतु महीतले सर्वस्य समृद्धिश्च भूयात् सुखमयादि सह एवमाराधये देवं पूजान्ते गिरिजापतिं ब्राह्मणां भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजामयाख्याता ख्याता श्रीगणेशाय नमः जय देवजगन्नाथ जय शङ्करशाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वर प्रद जय निराधार जय विश्वभराव्यय जय विस्वैकबंदेश जय नागेन्द्रभूषण जय गौरीपते शंभो जयचंद्राधशेखर जय कोट्यक संकाश जयानंद गुणाश्रय जय भद्र विरूपाक्ष जयाचिन्त्य निरञ्जन जय नाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य तस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा आरोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापाः शममयान्तु महितले सर्वसस्य समृद्धिश्च भोयात सुखमयादिसह एवम आराधये देवं पूजान्ते गिरिजापतिम ब्राह्मणां भोजयेत् पश्चात दक्षिणाभिश्च पूजयेत सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मयाख्याता शर्वाभीष्टफलप्रदा श्रीगणेशाय नमः जय जगन्नाथ जय शङ्करशाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वभरप्रदा जय नित्यनिराधार जय विश्वम्भराव्यय जय विस्वैकवंदेश जय भूषण जय गौरीपते शंभो जयचंद्राधशेखर जय कोट्यक संकाश अनंत गुणाश्रय जय भद्र विपाक्ष जयाचित्य निरंजन जयनाथ कृपा सिंधो जय भंजन जयदुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा आरोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात्सुखमयादिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी शर्वरोगनिवारणी शिवपूजा मया ख्याता शर्वाभीष्टफलप्रदा श्रीगणेशाय नमः जय देव जगन्नाथ जय शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वर प्रद निराधार जय विस्वंभराय जय विश्ववंदेश जय भूषण जय गौरीपते शंभो जय चंद्रार्धशेखर जयकोट्यर्कशङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा आरोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमयादिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत्पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजामयाख्याता ख्याता श्रीगणेशाय नमः जय देव जगन्नाथ जय शङ्करशाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वर प्रद जय निराधार जय विश्व्यय जय विस्वैकबंदेश जय नागेन्द्रभूषण जय गौरीपते शंभो जयचंद्राधशेखर जय कोट्यकशंकाश जय गुणाश्रय जय भद्र विपाक्ष जयाचिन्त्य जयनाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य तस्य च महाशोकनिमिष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा आरोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमयादिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता शर्वाष्टफल प्रदा श्री गणेशाय नमः जय देव जगन्नाथ जय शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वर प्रदार जय, जय विश्व्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते जयचन्द्रार्धशेखर जय जयानन्दगुणाश्रय जया जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जय नाथकृपासिन्धो जय भक्तार्तिभञ्जन जयदुस्तर जयदुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा आरोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात्सुखमयादिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् पश्चात् दक्षिणाभिश्च पूजयेत् शर्वपापक्षयकरी शर्वरोगनिवारणी शिवपूजा मया ख्याता शर्वाभीष्टफलप्रदा श्रीगणेशाय नमः जय देव जगन्नाथ जय शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वर प्रद निराधार जय विश्व्यय जय विस्वैकबवंदेश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्राधशेखर जयकोट्यर्कशङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिमिष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा आरोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यंतु दस्यवो राष्ट्रे जनाह संतु निरापद दुर्भिक्ष मरिसंतापा शमं यांतु महीतले सर्वस्य समृद्धिश्च भूयात् सुखमयादिशः एवं आराधये देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजामयाख्याता ख्याता श्रीगणेशाय नमः जय जगन्नाथ जय शङ्करशाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वर प्रद्य निराधार जय विश्वर जय विश्ववंदेश जय नागेन्द्रभूषण जय गौरीपते शंभो जयचंद्रार्धशेखर जय कोट्यर्क संस जयानंद गुणाश्रय जय भद्र विक्षक्ष जयाचिन्त्य जयनाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा आरोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमयादिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् पश्चात् दक्षिणाभिश्च पूजयेत् शर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा ख्याता शर्वाभीष्टफलप्रदा श्रीगणेशाय नमः जय देवजगन्नाथ जय शङ्करशाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वभरप्रदा जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते जयचन्द्रार्धशेखर जय जयानन्दगुणाश्रय जया जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जय नाथकृपासिन्धो जय भक्तार्तिभञ्जन जयदुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात्सुखमयादिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता शर्वाभीष्टफलप्रदा श्रीगणेशाय नमः जय देव जगन्नाथ जय शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्वर प्रद निराधार जय विस्वंभराय जय विश्ववंदेश जय भूषण जय गौरीपते शंभो जय चंद्रार्धशेखर जयकोट्यर्कशङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथकृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदा आरोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यंतु दस्य वो राष्ट्रे धनाह संतु निरापदः दुर्भिक्ष मरी संतापः शममयान्तु महीतले सर्वसस्य समृद्धिश्च भोयात सुखमया दिसः एव माराधये देवं पूजांते गिरिजापतिम ब्राह्मणां भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत पाप क्षय करी रोग निवारणी शिव पूजा मैया ख्याता शर्वाभीष्ट फल प्रदा प्रदोष स्तोत्रम संपूर्णम प्रदोष के दिन जो भी भक्त इस स्तोत्र का पाठ करता है भगवान शंभु की कृपा से उसके घर सुख शांति सौभाग्य आरोग्य और धन की प्राप्ति होती है आप पाठ अवश्रवण करें और यदि आप चैनल में नए हैं तो चैनल को सब्सक्राइब करें वीडियो शेयर करें लाइक करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को अवश्य दबाएं मिलते हैं अगले वीडियो में हर हर महादेव